कृपया कक्षायाः आरम्भः भवतु इति। भवान् एतस्मिन् संस्कृतसल्लापे पुनरेकवारं सर्वेषां स्वागतम्। कक्षा इति अहम् एतद् वक्तुं न इच्छामि। यत् एषः एकः सल्लापः, कथां शृणुमः, तेन सह किञ्चित् संस्कृतमपि पठामः इति। तर्हि अस्माकं गतसप्ताहस्य विषयः अनुवर्तते आषाढभूति जम्बुकदूती कथा इति। वयं जानीमः दमनकः नाम शृगालः अत्यन्तं दुःखितः नीरसितः इदानीं राजभवनात् बहिरिव अस्ति। कारणं तेन आनीतः सञ्जीवको नाम वृषभः तत्र पिङ्गळक नाम सिंहस्य अत्यन्तं निकटमित्रं जातं। तेन कारणेन अन्ये सर्वे इदानीं किञ्चित् दुःखिताः। तस्मिन् सन्दर्भे स्वस्यैव अभिनयस्य फलेन किं कष्टं भवति इति विषये तत्र दमनकः एकां कथां वदति। स्वस्यैव कारणेन स्वस्यैव दोषेण स्वयं कथं कष्टे पतति इति विषये बहुशः अस्माकमपि अनुभवः भवति। अस्माकमेव अपराधेन वयमेव कष्टे पतामः इति। तर्हि तादृश एकां कथाम् अत्र तु किञ्चित् इतोपि कठोरकथा अस्ति। तत्र कथं भवति इति तत्र कथा चलति स्म। आषाढभूति जम्बुकदूती कथा इति। तत्र कश्चन देवशर्मा इति जीवति स्म। देवशर्मा कश्चन परिव्राजकः तत्र एकत्र प्रतिवसति। सः तत्र परिव्राजकः मठं प्रति बहवः जनाः आगच्छन्ति। ते तस्मै किमपि तत्र किं वदामः उपायनं ददाति। तद् उपायनं वस्त्राणि यदा तथा सिल्क् वस्त्राणि इति कोशवस्त्राणि इत्यादिकं ददाति। तद् विक्रयणं कृत्वा प्रभूतं धनं सम्पादितवान् अस्ति। तस्य मठं तु नाम सुदृढं तत्र निर्मितमस्ति। धनं प्राप्य सः बहु तस्य रुचिः वर्धिता। तेन सः तद् धनं यस्मिन् प्रकोष्ठे स्थापयति तत्रैव आरात्रमादिनं सर्वं तत्रैव उपविशति। समीपे एव आषाढभूति नाम कश्चन परवित्तापहारी निवसति। सः एतस्य तस्य दृष्टिः तु आषाढभूति तस्य दृष्टिः तु देवशर्मणः धने आसीत्। तर्हि कथञ्चित् धनं स्वीकरणीयम् इति तस्य इच्छा। तर्हि सः पश्यति कथं चौर्यं कर्तुं शक्यते वा इति। तत्र भित्तिभेदादिकं कृत्वा गन्तुं शक्यते वा, तद् न शक्यते। तर्हि कथं करणीयं, तत्र किञ्चित् अन्यत् किमपि करणीयं भवति। मायाविश्वासः करणीयः भवति। मायावचनैः विश्वासः करणीयः भवति इति तस्य छात्रता स्वीकर्तव्या भवति। तर्हि एवं तत्र विश्वस्तः भूत्वा तत्र गत्वा किञ्चित् तस्य सकाशात् वञ्चनं कर्तुं शक्यते इति सः आषाढभूतिः धनसङ्ग्रहणार्थं चौर्यार्थं कञ्चित् उपायं षड्यन्त्रं योजयति। तदाधारेण एवं सः तत्र गत्वा एवं निश्चित्य अहं चिन्तयामि एतावत्पर्यन्तं वयं गतवर्गे वयं तत्र चिन्तितवन्तः। तत्र इतः किञ्चित् अग्रे गतं तदापि अहम् इतः पश्यामः वयम्। एवं निश्चित्य तस्य अन्तिकम् उपगम्य, कस्य अन्तिकम् उपगम्य, देवशर्मणः समीपं गत्वा आषाढभूतिः चोरः परवित्तापहारी तस्य समीपं गत्वा वदति ओं नमः शिवाय इति प्रोच्चार्य साष्टाङ्गं प्रणम्य च सप्रश्रयम् उवाच भगवन् असारः संसारः अयं गिरिनदीवेकोपमं यौवनं तृणाग्निसमं जीवितं शरदभ्रच्छाया सदृशा भोगाः स्वप्नसदृशो मित्रपुत्र प्रभृत्य वर्गसम्बन्धः एवं मया सम्यक् परिज्ञातं तत् किं कुर्वतो मे संसारसमुद्रोत्तारणं भविष्यति इति। सः गत्वा वेदान्ती इव तस्य पुरतः गत्वा वदति एषः संसारः असारः निस्सारः साररहितं गिरिनदीवेकोपमं यौवनम् अर्थात् गिरेः
यदा नदी प्रवहति गिरेः उपरितः नदी यदा प्रवहति तादृशवेगेन यौवनं गच्छति। तृणाग्निसमं जीवितं, यदा तृणौ अग्नि यदा स्थापयति एकक्षणेन तद् भस्म भवति, तादृशं जीवितं। शरदभ्रच्छाया सदृशा भोगाः, तद् आगच्छति गच्छति, शरत्कालस्य मेघाः इव, तद् केवलम् एवं तिष्ठति इति न। स्वप्नसदृशो मित्रपुत्रभृत्यवर्गसम्बन्धः, एतत् सर्वं स्वप्न इव अस्ति, मित्राणि पुत्राः भृत्यवर्गाः एते सर्वे सम्बन्धाः। एवं मया सम्यक् परिज्ञातम्, एतत् सर्वम् अहम् इदानीं ज्ञातवान् जीवने। तर्हि तत् किं कुर्वतः मे संसारसमुद्रोत्तारणं भविष्यति। किं कुर्वतः मे, इदानीम् अहं किं करिष्यामि, यदा किं कृत्वा अहं संसार उद्धरणं करिष्यामि इत्युक्ते संसारसागरात् अहम् अग्रे गच्छामि। संसारसागरस्य संसारसमुद्रं तस्य उत्तरणं करिष्ये भविष्यति मम। उत्तरणं नाम तस्य किं वदामि, तत्र तत्र तस्य समुद्रलङ्घनम्, अर्थात् एतत् संसारसागरात् कथं मम मोचनं भवति, मोक्षः भवति इति सः। एतावत्पर्यन्तं वयं गतसप्ताहे एवम् आषाढभूतिः षड्यन्त्रं कृत्वा तत्र गत्वा देवशर्मणः पुरतः एवम् उपस्थापयति। तत् श्रुत्वा देवशर्मा सादरमाह, वत्स धन्योऽसि त्वं यत् प्रथमे वयसि एवं विरक्तभावः। प्रथमे वयसि इत्युक्ते प्रथम आषाढभूति इदानीं फस्ट् स्टाण्डर्ड् छात्रः इत्यर्थे न उक्तमस्ति। तत्र प्रथमे वयसि इत्युक्ते प्रथमे वयसि इत्युक्ते इदानीं यौवनावस्थायाम् इत्युक्ते तदा यदा तेषां तत्र प्रथमभागः जीवनस्य यौवनभागः, तत्र यदा बाल्यं कौमारं यौवनं जरा इत्यादिकम् अस्ति तद् नास्ति इति न, परन्तु अत्र यौवनावस्थायामेव प्रथमे वयसि एवं विरक्तभावः, अर्थात् भवान् बहु धन्यः अस्ति। उक्तं च यतः पूर्वे वयसि यः शान्त स शान्त इति मे मतिः। तत्र पुनः अग्रे वदति, धातुषु क्षीयमाणेषु शमः कस्य न जायते। पश्यतु, एतत् बहु सत्यमस्ति। यदा किमस्ति, पूर्वे वयसि यः शान्तः, पूर्वे वयसि यः शान्तः इत्युक्ते कः अर्थः, यौवने एव यस्य मनसि यदि शमः उत्पद्यते सः एव वस्तुतः शान्तः, सः एव वस्तुतः शान्तः। धातुषु क्षीयमाणेषु शमः कस्य न जायते। अरे वार्धक्यावस्थायां धातुषु क्षीयमाणेषु इत्युक्ते शरीरे यदा वार्धक्ये यदा इन्द्रियाणि यदा दुर्बलानि भवन्ति, इन्द्रियाणि दुर्बलानि भवन्ति, को वा न शान्तः भवेत्, को वा न शान्तः भवेत्। इन्द्रियाणि दुर्बलानि भवन्ति, एकस्मात् प्रदेशात् उत्थाय अपरत्र गन्तव्यं चेत् परसहायम् आवश्यकं भवति। तस्मिन् काले तु सर्वे शान्ताः भवन्ति, परन्तु यथार्थरूपेण शान्तः इत्युक्ते पूर्वे वयसि यः शान्तः सः शान्तः इति। तर्हि धातुषु क्षीयमाणेषु इति धातुषु क्षीयमाणेषु इत्युक्ते कः अर्थः, धातुषु क्षीयमाणेषु इत्युक्ते यदा वार्धक्यं भवति, शरीरस्य इन्द्रियाणि दुर्बलानि भवन्ति, तदा तु सर्वेषामपि किं भवति, शान्तता भवति इति। तदा जनाः भगवद्गीतां पठितुम् आरम्भं कुर्वन्ति। आदौ चित्ते ततः काये सतां सम्पद्यते जरा, असतां तु पुनः काये नैव चित्ते कदाचन। एतदपि एकः उत्तमः श्लोकः। पश्यतु, सतां सज्जनानां, सताम् इत्युक्ते सत्पुरुषाणां कथं भवति, शान्तता जरा आदौ चित्ते जरा भवति। तेषां किं भवति, तेषां चित्ते मनांसि, तेषां मनसि वार्धकं सम्पद्यते आदौ, अर्थात् मनसि तेषां वार्धक्यं भवति, तदनन्तरं शरीरे भवति। प्रथमं मनसि जरा भवति, तदनन्तरं पुनः सतां, पश्यतु, सताम् आदौ चित्ते ततः काये जरा भवति। सत्पुरुषाणां प्रथमं चित्ते जरा भवति, मनसि जरा भवति। मनसि किं वदामः, मनसि तत्र तितिक्षा भवति, तितिक्षाभावः भवति, तदनन्तरं शरीरे काये। असतां तु पुनः काये नैव चित्ते कदाचन। असतां तु पुनः काये,
असदाम् असत्पुरुषाणाम् असत्पुरुषाणां तु गच्छता कालेन शरीरे तु जरा भवति, नैव चित्ते कदाचन, चित्ते तु कदापि जरा न भवति। तत्तु यदा ते सर्वदा भोगुलुलुवाः भवति मरणपर्यन्तम् इति असत्पुरुषाणां विषये वदति। तर्हि तर्हि एवम् उक्त्वा यच्च त्वं मां संसारसागर उत्तरण उपायं पृच्छसि तत् श्रूयताम्। सः वदति, अच्छा भवान् अस्मिन् वयसि आगत्य मम पुरतः त्वं मां संसारसागर उत्तरण उपायं पृच्छसि, संसारसागरात् कथम् उत्तरणं कर्तुं शक्यते इति उपायं पृच्छसि, तत् श्रूयताम्। इदानीं भवान् तत् शृणोतु, कथं भवति इति, तत् कथं भवति इति शृणोतु। शूद्रो वा यदि वान्योऽपि चण्डालोऽपि जटाधरः दीक्षितः शिवमन्त्रेण स भस्माङ्गः शिवो भवेत्। सः वदति, कोऽपि जनः, सः शूद्रः वा भवतु, अन्यः वा स्यात्, यदि वा अन्यः अपि भवतु, चण्डालः स्यात् अथवा कोऽपि वा भवतु, अर्थात् शूद्रः वा अन्ये वा अथवा चण्डालः वा भवतु, तत्र सः जडाधरः भूत्वा यदा सर्वं त्यक्त्वा जडाः धृत्वा शिवमन्त्रदीक्षां स्वीकृत्य तत्र दीक्षितः जडाधरः भूत्वा शिवमन्त्रेण दीक्षितः भवति, तर्हि अनन्तरं सः भस्माङ्गः भवति, सः शिवः एव भवति इत्यर्थः। सः कोऽपि वा भवतु, तस्य एवं सः कस्मिन् कुले जातः इति किमपि नास्ति। शूद्रः वा भवतु, यदि वा अन्यः अपि वा भवतु, चण्डालोऽपि वा भवतु, परन्तु सः शिवमन्त्रेण दीक्षितः जडाधरः सभस्माङ्गः, तर्हि शिवः भवेत्, शिवः भवेत् इति। शिवः भवेत् इत्युक्ते सः शिवसदृशः भवेत् इति। एषः बहु एतस्य उपरि आषाढभूतेः उपरि देवशर्मणः महान् विश्वासः जातः। तर्हि सः सर्वम् एवमेवं कथयति। तदनन्तरं पुनः अग्रेपि वदति सः, ओं नमः शिवाय इति षडक्षरेण मन्त्रेण पुष्पमेकमपि स्वयं लिङ्गस्य मूर्ध्नि यो दद्यात् न स भूयोऽपि जायते। एतदपि तमुपदिशति। किं? षडक्षरेण मन्त्रेण, षडक्षरमन्त्रो नाम ओं नमः शिवाय इति। षडक्षरेण मन्त्रेण पुष्पमेकमपि स्वयं एकमपि पुष्पं शिवलिङ्गस्य मूर्ध्नि यः दद्यात्, शिवलिङ्गस्य मूर्ध्नि यः स्थापयेत्, न स भूयोऽपि जायते, सः पुनः तस्य जन्म न भवति इत्यपि उक्त्वा अग्रे गच्छति सः। तत् श्रुत्वा आषाढभूतिः नटः, आषाढभूतिः कपटः, सः आषाढभूतिः किं करोति? तत् श्रुत्वा आषाढभूतिः किं करोति? तत् पादौ गृहीत्वा सप्पश्रयम् इदमाह, अत्यन्त विनयेन तस्य पुरतः एवं कथयति, इदमाह किमाह? भगवन् तर्हि दीक्षया मे अनुग्रहं कुरु, अर्थात कृपया भवान् एवं करोतु, इदानीं मम दीक्षादानेन मम अनुग्रहं करोतु, मयि भवतः अनुग्रहः भवतु इति। अर्थात दीक्षा यदा मां शिष्यरूपेण भवान् स्वीकरोतु इति उक्तवान् सः। देवशर्मा आह, देवशर्मा उक्तवान्, अनुग्रहं ते करिष्यामि, अनुग्रहं ते करिष्यामि। परन्तु देवशर्मा अपि पूर्णरूपेण एवं परिव्राजकः नास्ति, सोऽपि धनलोलुपः अस्ति। तेन कारणेन तस्य मनसि अपि चिन्ता अस्ति। सः वदति, अनुग्रहं ते करिष्यामि, तत्र संशयः नास्ति, अनुग्रहस्य कृते कापि समस्या नास्ति, अनुग्रहं तव अनुग्रहं करिष्यामि। परन्तु एवमस्ति, रात्रौ त्वया मठं मध्ये न प्रवेष्टव्यम् इति नियमं करोति सः। पश्यतु, एतस्य इच्छा आसीत् रात्रौ तत्रैव स्थातुं, परन्तु देवशर्मा वदति, तत्सर्वम् अहं करिष्यामि, भवते दीक्षां ददामि, परन्तु रात्रौ किं न करणीयं? रात्रौ त्वया मठमध्ये न प्रवेष्टव्यं, रात्रौ भवान् किं मठे भवता न आगन्तव्यं, तत्र तु भवतां प्रवेशः नास्ति, तत्र आगन्तव्यं न आगन्तव्यं भवता इति सः वदति।
तर्हि किं तत्र अनन्तरं सः वदति किं वदति इति पश्यामः। मठमध्ये न प्रवेष्टव्यं। यत्कारणं किमस्ति, यत्कारणं निस्सङ्गता यतीनां प्रशस्यते तव च ममापि च। यत्कारणम् इति तत्र किमस्ति, यतीनां निस्सङ्गता, सः बहु तेषां कुत्रापि सङ्गः न स्यात्, कुत्र कुत्र वासं करोति, कुत्र शयनं करोति इत्यादि विषये यतीनां निस्सङ्गता एव प्रशस्ता, निस्सङ्गता एव प्रशस्यते, अर्थात् तद् तेषाम् अत्यन्तं महत्त्वं। तव च ममापि च, तव ममापि च ममापि निस्सङ्गता अपेक्षिता, भवते अपि निस्सङ्गता अपेक्षिता, द्वयोरपि निस्सङ्गता अपेक्षिता इति वदति। तदपि उपदेशरूपेण वदति, परन्तु तस्य उद्देशः नाम मठस्य अन्ते केनापि न भवितव्यम् इति अस्ति, परन्तु तदपि सः एवं तत्त्वरूपेण उपदिशति। अस्तु, उक्तं च यतः तस्मिन् विषये सः एकं कथं जनाः नश्यति, अर्थात् कथं सर्वं नष्टं भवति इति विषये एकं श्लोकं वदति। उक्तं च यतः दुर्मन्त्रात् नृपतिर्विनश्यति, यतिः संगात् सुतो लालनात्, विप्रो अनध्ययनात्, कुलं कुतनयात्, शीलं खलोपासनात्, मैत्री च प्रणयात्, मैत्री च प्रणयात्, समृद्धिरनयात्, स्नेह प्रवासाश्रयात्, स्त्री गर्वात्, अनवेक्षणादपि कृषि, त्यागात् प्रमादात् वनम्, त्यागात् प्रमादात् धनम् इति। एतत् सर्वम् एवमस्ति। किं कथं नश्यति, किं कथं नश्यति इति विषये वदति। राजा नृपतिः दुर्मन्त्रात् विनश्यति। राजा किं भवति, दुर्मन्त्रणात् विनश्यति। राज्ञः परिपार्श्वे ये तिष्ठन्ति ते दुर्मन्त्रणं कुर्वन्ति, तर्हि तेषां नाशः, तस्य राज्ञः नाशः भवति। यतिः संगात्, सन्यासी यतिः अन्येषां संगात् नश्यति। सुतो लालनात्, सुतः पुत्रः अपत्यम्, अतिलालनात् नश्यति, अतिलालनात् नश्यति। पुनः विप्रो अनध्ययनात्, विप्रः कथं, ब्राह्मणः अनध्ययनात् नश्यति। कुलं कुतनयात्, कुलं कथं नश्यति, कुतनयात् दुष्टपुत्रेभ्यः नश्यति। तदनन्तरम् अग्रे किमस्ति, खलो शीलं खलोपासनात्, दुष्टजनसेवया, दुष्टजनसंसर्गेण शीलं नश्यति। मैत्री च अप्रणयात्, प्रणयाभावेन स्नेहाभावेन मैत्री नश्यति। समृद्धि अनयात्, अर्थात् तत्र पश्यति, मैत्री च प्रणयात् समृद्धिरनयात्, समृद्धि यथा नयरहितव्यवहारेण, नयः नास्ति, नयरहित प्लानिंग नास्ति, नयरहित व्यवहारेण समृद्धि नश्यति। स्नेह प्रवासाश्रयात्, स्नेहः प्रवासात् नश्यति। स्त्री गर्वात्, स्त्री स्वरूपादि विषयक गर्वात् नश्यति। स्त्री गर्वात्, अनवेक्षणात् अपि कृषि, कृषि नश्यति। कथं नश्यति, सम्यक् यदि तस्य अवेक्षणं न करोति, सम्यक् तन्न पश्यति, तर्हि कृषि नश्यति। धनं त्यागात् अनवधानात्, तत्र धनं प्रमादात्, अर्थात् धनं त्यागात्, त्यागम् इत्युक्ते अतिदानात् अथवा एवं भवति, अनवधानात् च धनं नश्यति इति। एतत् सर्वम् एतस्य नाशद्वाराणि, एतानि सर्वेषां नाशद्वाराणि इति उक्त्वा अग्रे कथयति सः। तत्त्वया व्रतग्रहणानन्तरं मठद्वारे तृणकुटीरके शयितव्यम् इति। इदानीं किम् उक्तवान् सः, तत्त्वया भवता किं करणीयं, व्रतग्रहणानन्तरं भवता इदानीं व्रतः स्वीक्रियते, व्रतस्वीकरणानन्तरं मठद्वारे कुटीरके शयितव्यम् इति। अर्थात् तत्र एक तृणस्य कुटीरः भवति, तत्र भवता वासः करणीयः इति उक्तम्। मठद्वारे तृणकुटीरके शयितव्यम् इति। स आह, भगवन् भवदादेशः प्रमाणम्,
परत्र हि तेन मे प्रयोजनं। सोऽपि बहु अत्यन्तं विनयेन वदति। किं वदति? स आह भगवन् भवदादेशः प्रमाणं। भवतः यः आदेशः अस्ति तद् मम कृते प्रमाणं। किमर्थं? तेन प्रमाणेन परत्र हि प्रयोजनम्। अर्थात् मम प्रयोजनं भवति। कदा प्रयोजनं भवति? तेन परत्र प्रयोजनं भवति। परत्र इत्युक्ते परलोके। परलोके मम प्रयोजनं भवति। अथ कृतशयनसमयं देवशर्मा दीक्षानुग्रहं कृत्वा शास्त्रोक्तविधिना शिष्यताम् अनयत्। शिष्यताम् अनयत्। शिष्यताम् अनयत् इति तं शिष्यत्वेन स्वशिष्यम् अकरोत्। तं स्वशिष्यरूपेण स्वीकृतवान्। कदा? कृतशयनसमयं। यदा शयनकाले, शयनसमयः कः इति निश्चितः तत्र। अतः कृतशयनसमयं, कदा आषाढबुधिमठात् बहिः गन्तव्यं, कदा शयनं करणीयम् इति निर्णयः जातः। कृतशयनसमयं देवशर्मा दीक्षा अनुग्रहं कृत्वा, अर्थात् तत्र दीक्षां दत्त्वा, दीक्षानुग्रहं कृत्वा शास्त्रोक्तविधिना, शास्त्रे प्रतिपादितेन रूपेण शिष्यताम् अनयत्। तं स्वशिष्यम् अकरोत् इत्यर्थः। सहापि चटुलः किं कृतवान्? सोऽपि हस्तपादावमर्दनेन पत्रिकानयनादिगया च परिचर्यया तं परितोषम् अनयत्। सोऽपि किं कृतवान्? हस्तपादादि संमोहनं करोति, अर्थात् तस्य हस्तपादादि संवाहनं करोति, अवमर्दनं करोति। अर्थात् पुनः पत्रिकानयनादि तस्य तालपत्रादिकं यत्किमपि तस्य लेखनीयं तत् करणीयं, तादृश पत्रिकानयनादिगया सेवा इत्यर्थः। पत्रिकानयनादिगया च परिचर्यया च परितोषम् अनयत्। अर्थात् तस्य परितोषं प्राप्तवान् सः। अर्थात् एवं तस्य महान् आनन्दः जातः। परिचर्यया च तं परितोषम् अनयत्, परितोषं प्रापितवान्। इत्युक्ते देवशर्मा इदानीम् अत्यन्तम् आनन्दितः एतस्य सेवया। पुनः तथापि मुनिः कक्षान्तरात् मात्रां न मुञ्चति स्म। तथापि एतत् सर्वं भवति सम्यक्, तथापि एतत् सर्वमपि भवति चेदपि मुनिः, परिव्राजकः देवशर्मा कक्षान्तरात्, तस्य प्रकोष्ठात् मात्रं बहिः, तत्र कक्षान्तरात् मात्रां न मुञ्चति स्म। कदापि तत्र स्थापित धनराशिं न त्यजति स्म। अर्थात् तस्यैव उपरि तस्य दृष्टिः आसीत्, तस्य विचारः आसीत्। कस्य? देवशर्मणः। अग्रे इदानीं कालः अग्रे गच्छति। कालः अग्रे गतः। तत्र कालस्य अग्रगमनेन सह देवभूतिः अपि इदानीं आषाढभूतिः अपि इदानीं किञ्चित् चिन्तितवान्, चिन्तायाम् अस्ति। पश्यतु, अथैवं गच्छति काले आषाढभूतिः चिन्तयामास। इदानीं कालः अग्रे गच्छति, आषाढभूतिः चिन्तयामास। किं चिन्तयामास? अहो, न कथञ्चिदेष मे विश्वासम् आगच्छति। तत् किं दिवापि शस्त्रेण मारयामि, किं वा विषं प्रयच्छामि, किं वा पशुधर्मेण व्यापादयामि इति। इदानीं तस्य क्षमापि नष्टा। सः तु धनं स्वीकर्तुम् आगतवान्, सः तु मोक्षप्राप्तिनिमित्तम् आगतवान् नास्ति। तेन कारणेन सः चिन्तयति, अहो, न कथञ्चिदेष मे विश्वासम् आगच्छति। इदानीं पर्यन्तमपि एषः मयि विश्वासं न स्थापयति, एषः मयि न विश्वसिति। तत् किं दिवापि शस्त्रेण मारयामि? इदानीम् एतं किं करिष्यामि? दिने एव शस्त्रेण मारयामि वा? किं वा विषं प्रयच्छामि? एतस्मै किञ्चित् विषं दत्त्वा मारयामि वा? किं वा पशुधर्मेण व्यापादयामि? पशुधर्मेण व्यापादयामि, तस्य मुखं नासिकां च बन्धनं कृत्वा पशुधर्मेण व्यापादयति इति तदेव। मुखं नासिका च बन्धनं कृत्वा तं श्वासोच्छ्वासम् अवरुद्ध्य तं व्यापादयामि वा, मारयामि वा इति। तत्र पशुमिव कण्ठावरोधेन, तदा मुखं वा कण्ठावरोधेन एतं व्यापादयामि वा इति। एवं चिन्तयतः तस्य देवशर्मणोऽपि शिष्यपुत्रः कश्चित् ग्रामात् आमन्त्रणार्थं समायातः। इदानीं कथायाः ट्विस्ट् भवति। तत्र
एवं चिन्तयतः एवं यदा चिन्तयन् आसीत् सः तस्मिन् समये एतस्य देवशर्मणः अपि कश्चन शिष्यपुत्रः कश्चित् ग्रामात् आगतः तत्र आमन्त्रणार्थं समायातः तत्र तं निमन्त्रयितुं तत्र आमन्त्रणं कर्तुम् आगतः तत्र तस्य ग्रामं प्रति प्राह च भगवन् पवित्रारोपणकृते मम गृहम् आगम्यताम् इति। पवित्रारोपणो नाम कश्चन उत्सवः गृहेषु भवन्ति। तर्हि पवित्रारोपण उत्सवार्थं तत्र साधव्यमपि तद् द्वित्रिदिनानि भवन्ति तानि तद् सः उत्सवः। तर्हि पवित्रारोपणकृते मम गृहम् आगम्यताम् इति। तत्र पवित्रारोपणो नाम उत्सवः। तद् उत्सवनिमित्तं तत्र एवमस्ति देवस्य पवित्रारोपण महोत्सवः भवति। तत्र किञ्चित् कानिचन दिनानि तत्र भवन्ति तदर्थं। तर्हि भवान् तत्र तेषु दिनेषु मम गृहम् आगच्छतु इति उक्तम्। तच्छ्रुत्वा देवशर्मा आषाढभूतिना सह प्रहृष्टमनाः प्रस्थितः। आषाढभूति तेन सह शिष्यः अस्ति खलु सः तं स्वीकृत्य प्रहृष्टमनाः बहु आनन्दितः भूत्वा पवित्रारोपण नामके उत्सवे भागं स्वीकर्तुं सः एतेन सह प्रस्थितः। प्रहृष्टमनाः प्रस्थितः अत्यन्त सन्तुष्टः सन् प्रस्थितः सः। अतएवं तस्य गच्छतः अग्रे काचित् नदी समायाता। यदा गमनकाले मार्गे मध्यमार्गे काचित् नदी दृष्टा। तत्र एका नदी अग्रे ग्रामः तां दृष्ट्वा मात्रामिति धनराशिं मात्राम् इत्युक्ते धनराशिम् इदानीं धनराशिं हस्ते स्थापितवान् गृहेण स्थापितवान्। यदा सः एकं भाण्डं कृत्वा स कक्षे एव स्थापितवान् सर्वं स्वीकृत्य एव गच्छति सः मूर्खः परममूर्खः अस्ति। पश्यतु तां दृष्ट्वा नदीं दृष्ट्वा कक्षान्तरात् अवतार्य मात्रां कक्षान्तरात् अवतार्य मात्रामिति धनराशिं कक्षे स्थापितवान् अस्ति। कक्षान्तरात् अवतार्य कन्थामध्ये सुगुप्तां निधाय स्नात्वा देवार्चनं विधाय तत्र एवमस्ति धनराशिं कक्षान्तरात् अवतार्य तत्र कन्थामध्ये स्थापितवान्। कन्था इत्युक्ते वस्त्रग्रन्थि भवति। वस्त्रस्य वस्त्रस्य एक बन्धनं तस्य अन्तः स्थापयित्वा निगूढरूपेण परन्तु सः तेन सह आषाढभूति नाम चोरः अस्ति कक्ष। तर्हि कन्थामध्ये सुगुप्तां निधाय अत्यन्तं रहस्यरूपेण स्थापयित्वा स्नात्वा देवार्चनं विधाय तदनन्तरम् आषाढभूतिम् इदमाह। तर्हि सः स्नानं कृतवान्। स्नानादिकं कृत्वा देवपूजा इत्यादिकं विधाय तदनन्तरम् आषाढभूतिम् इदमाह। आषाढभूतिम् उद्दिश्य सः एवम् उक्तवान्, भो आषाढभूते यावदहं पुरीशोत्सर्गं कृत्वा समागच्छामि तावदेषा कन्था योगेश्वरस्य सावधानतया रक्षणीया इत्युक्त्वा गतः। सः उक्तवान् एवमस्ति, इदानीम् अहं किञ्चित् कालम् अहं किञ्चित् शौचालयं गत्वा आगमिष्यामि। यावदहं पुरीशोत्सर्गं कृत्वा समागमिष्यामि मलविसर्जनं कृत्वा समागच्छामि तावदेषा कन्था तद्वस्त्रभाण्डमस्ति कन्था योगेश्वरस्य तद् कस्य अस्ति योगेश्वरस्य अस्ति शिवस्य अस्ति। सः तस्य पुरतः वदति एवं वदति एतद् योगेश्वरस्य कन्था अस्ति सावधानतया रक्षणीया। एतद् अत्यन्त किं भवति सावधानतया एतद् जागरूकतया एतस्य रक्षणं करणीयम् इत्युक्त्वा चोरस्य हस्ते एव धनं दत्त्वा एषः इदानीं शौचालयाय गतवान्। अर्थात् चोरमेव धनरक्षणार्थं स्थापय्य सः एवं गतवान्। तत्र पश्यतु रक्षणीया इत्युक्त्वा गतः। आषाढभूतिरपि तर्हि अग्रिममस्ति। आषाढभूतिरपि तस्मिन् अदर्शनीभूते मात्रामादाय सत्वरं प्रस्थितः। एतस्मिन्नेव समये किं जातम्, आषाढभूति किं कृतवान्, तस्मिन् अदर्शनीभूते यदा सः नेत्राभ्यां यदा किञ्चित् बहिर्गतः पुरतः यदा इदानीम् अदर्शनीभूतः तदा मात्राम् आदाय मात्रामिति धनराशिं स्वीकृत्य सत्वरं तदा प्रस्थितः। देवशर्मापि छात्रगुणानुरञ्जितमनाः सुविश्वस्तः यावदुपविष्टः तिष्ठति तावत्
हुडुयूथमेध्ये हुडुयुद्धम् अपश्यत्। सः एवं तत्र गतवान्। तस्मिन् एवम् अस्ति, यदा सः तत्र यदा दृष्टेः अगोचरः जातः स गतवान् खलु, तस्मिन् समये एतस्मिन् समये देवशर्मणः मनसि किं चलति? छात्रगुणानुरञ्जितमनः सः तस्य स्वस्य छात्रस्य आषाढभूतेः विषये तस्य सद्गुणानां चिन्तनेन अत्यन्तं प्रसन्नः जातः। कः? देवशर्मा। आषाढभूति किं कृतवान्? तस्य धनं चौर्यं कृत्वा पलायितः। परन्तु देवशर्मा तत्र किं चिन्तयति? आषाढभूतेः सद्गुणान् चिन्तयति उपविश्य। अनन्तरम् अत्यन्तं प्रसन्नः सुविश्वस्तः यावद् उपविष्टः तत्र तस्मिन् पूर्णतः विश्वस्य सः मलविसर्जनार्थं तत्र उपविष्टः। तदनन्तरं तदर्थम् उपविष्टः। तस्मिन् समये यदा मलविसर्जनार्थं सः तत्र उपविष्टः, तस्य पुरतः किञ्चित् हुडुयूथं दृष्टं। हुडुयूथम् इति मेषानां समूहः, हुडुयूथम् इति अजसमूहः, मेषानां समूहः। तत्र हुडुयुद्धम् अपश्यत्। हुडुयुद्धम् अपश्यत् इति। हुडुयुद्धम् इत्युक्ते कः अर्थः? तत्र हुडुयुद्धं नाम तत्र किमस्ति? तत्र हुडुयुद्धमिति एतयोः मध्ये युद्धं, मेषयोः, यदा यदा द्वयोः मेषयोः मध्ये यद् हुड इत्युक्ते, हुडु इत्युक्ते मेषः, तर्हि तयोः कलहः हुडु इति। तर्हि सुवर्णरोमदेहः ये मेषाः भवन्ति, अजाः भवन्ति, ते हुडु इत्युच्यन्ते, हुडुयूथः। तन्मध्ये हुडुयुद्धम् अपश्यत्। तत्र हुडुयुगलस्य युद्धं चलति स्म। अथ तत्र कथं? रोषवशात् हुडुयुगलस्य दूरम् अपसारणं कृत्वा भूयोपि समुपेत्य ललाटपट्टाभ्यां प्रहरतः भूरि रुधिरं पतति। कथमस्ति? भवन्तः कदाचित् दृष्टवन्तः स्युः। मेषयोः युद्धं नाम किं भवति? ते पृष्ठतः द्वौ गच्छतः, तदनन्तरं वेगेन पुरतः आगत्य द्वयोः ललाटपट्टाभ्यां प्रहरणं भवति। पुनः पृष्ठतः गच्छति, पुनः आगत्य प्रहरणं भवति। एवं हुडुयुद्धं चलति द्वयोः। तर्हि अत्रापि एवमेव तत्र किमस्ति? दूरम् अपसरणं कृत्वा एवं रोषवशात् हुडुयुगलस्य दूरम् अपसरणं भवति। तदनन्तरं वेगेन प्रत्यायाति। एवम् आगत्य किं करोति? ललाटपट्टाभ्यां प्रहरतौ। तत्र किं भवति? द्वयोः अपि ललाटात् किं भवति? भूरि रुधिरं रक्तं पतति। तत्र कश्चन जम्बुकः तिष्ठति। सः शृगालः जम्बुकः किं करोति? सः किं करोति? तच्च जिह्वालौल्येन तत्र अजयोः रक्तं पतति। यदा अस्माकमपि एवं भवति खलु, यदा कदाचित् उत्तमं किमपि खाद्यं पश्यामः, कदाचित् मुखे किञ्चित् लालारसः भवत्येव। यदि अस्माकं प्रियं किमपि भोजनं कुत्रचित् दृश्यते, तर्हि किञ्चित् मुखे जलं तु भवत्येव सर्वेषां, निश्चयेन भवति। तद्वत् जम्बुकस्यापि मुखे एतयोः अजयोः रक्तं दृष्ट्वा जिह्वालौल्यम् अभवत्। जिह्वालौल्यं नाम किमस्ति? जिह्वालौल्यं नाम एवमस्ति। जिह्वालौल्यं नाम एतत् किं वदामः वयं? जिह्वाचापल्यम् अभवत्। अर्थात् तत्र गत्वा सः किं करोति स्म? रङ्गभूमिं प्रविश्य आस्वादयति। यदा अजौ पृष्ठतः अजयोः अपसरणं भवति, तस्मिन् समये जम्बुकः तन्मध्ये गच्छति, तत्र पतितं रक्तं पिबति, प्रत्यायाति। पुनः अपि अजयोः घट्टनं भवति, तदा रक्तं पतति, जम्बुकः गत्वा तत् पतति। तर्हि एषः तत्र एतत् दृष्टवान्। तच्च जम्बुकः जिह्वालौल्येन रङ्गभूमिं प्रविश्य आस्वादयति, रक्तं रुधिरम् आस्वादयति। तदा देवशर्मणः मनसि कश्चन विचारः जातः। देवशर्मापि तद् आलोक्य किं व्यचिन्तयत्? सः किमपि चिन्तितवान्। किं चिन्तितवान्? अहो, मन्दमतिरयं जम्बुकः। एष जम्बुकः तु मतिमन्तः अस्ति। किमर्थं? यदि कथमपि
अनयोः संघट्टे पतिष्यति तन्नूनं मृत्युमवाप्स्यति इति वितर्कयामि, इति अहं वितर्कयामि, इति अहं चिन्तयामि। किं चिन्तयामि? अहं मन्दमतिः एषः। किमर्थम्? एतयोः संघट्टे यदि मध्ये एषः पतति चेत्, यदा रक्तं पिबति तन्मध्ये एतयोः संघट्टः भवति, परस्परं संघट्टनं भवति, तर्हि एतस्य तयोः द्वयोः मस्तकयोः ललाटयोः मध्ये एषः भवति जम्बुकः, तर्हि जम्बुकस्य मरणं तु भवत्येव इति चिन्तितवान् सः। तत् कथमपि अनयोः संघट्टे पतिष्यति तन्नूनं मृत्युमवाप्स्यति इति वितर्कयामि। अहमेवम् इदानीं वितर्कयामि इति त्वमेवं चिन्तयामि इति। एवं चिन्तयन्नेव क्षणान्तरे च तथैव रक्तास्वादन, तथैव किं जातं? रक्तास्वादन किमस्ति? एकनिमेषः, मम पठितुं किञ्चित् कष्टम् अनुभवम्। अस्तु, तर्हि रक्तास्वादन लौल्यात् इति अस्ति। अहं तत्र पठितुं किञ्चित् कष्टम् अनुभूतवान्। रक्तास्वादन लौल्यात् इत्युक्ते रक्तास्वादनस्य चापल्येन, रक्तास्वादनस्य मोहेन लौल्येत् मध्ये प्रविष्टः सः किम् अभवत्? मध्ये प्रविश्य आस्वादयति। तत्र किं जातमिति? प्रविश्यः तयोः शिरसम्पादे पतितः मृतश्च शृगालः। अर्थात् किम् अभवत्? यथा देवशर्मणा चिन्तितं तदेव तत्र जातं। क्षणान्तरे च तथैव किं जातं? रक्तास्वादन लौल्यात् यद्मध्ये प्रविशः तयोः शिरसम्पादे किम् अभवत्? शिरसम्पादे पतितः एषः मृतः। कः? जम्बूकः, शृगालः तत्र मृतः। यदा एषः चिन्तितः तदेव स उक्तवान्। ततो देवशर्मा प्राह जम्बुको हुडुयुद्धेन इति। तत्र अस्माकं कथायाः प्रथमः भागः। यदा वयं तत्र कथायाः आरम्भं कृतवन्तः तत्र एकं वाक्यं वयं च षाढभूमिना तन्तुवायेन त्रयो दोषा स्वयंकृताः इति। तत्र प्रथमः दोषः एषः जम्बुको हुडुयुद्धेन इति। तत्र किमपि कार्यं तत्र नासीत्। तर्हि स्वयं गत्वा स्वयंकृत अपराधेन जम्बुकः मृतः इति तत्र प्रथम स्वयंकृतदोषस्य उदाहरणम् एतत्। इदानीं कथा अग्रे गच्छति। देवशर्मापि किं करोति? इदानीं देवशर्मा, ततः देवशर्मा प्राह इति उक्तं जम्बुको हुडुयुद्धेन इति। देवशर्मापि तं शोचमानो मात्रामुद्दिश्य शनैः प्रस्थितः यावद् आषाढभूतिं न पश्यति ततः च औत्सुक्येन शौचं विधाय यावत् कन्थामालोकयति तावन्मात्रा न पश्यति। तत्र एवमस्ति। इदानीं किं जातं? तत्र देवशर्मापि तं शोचमानो, अर्थात् एतद् शोचमानः तस्य तत्र अस्ति खलु। यदा इदानीं शृगालः मृतः तं दृष्ट्वा एवं ततः उत्थाय तस्य कन्थः अस्ति खलु, तस्य यस्य हस्ते तत् दत्तवान् आसीत् आषाढभूति समीपं, तदुद्दिश्य शनैः प्रस्थितः यावद् आषाढभूतिं न पश्यति। अर्थात् तत्र यदा गतवान् तदा, परन्तु तत्र आषाढभूतिः नास्ति, आषाढभूतिं न पश्यति। ततः च औत्सुक्येन शौचं विधाय इदानीम् उद्विग्नः सः कन्थाम् आलोकयति, तावन्मात्रा न पश्यति। कन्था दृश्यते, तत् कन्था अस्ति, भण्डः अस्ति, देवभूतिः नास्ति, परन्तु सः तस्य अन्तः यदा पश्यति तत्र किमस्ति? तावन्मात्रा न पश्यति, तावन्मात्रां न पश्यति। इत्युक्ते तत्र किं नास्ति?
तस्य यत्किमपि तत्र स्थापितवान् आसीत् धनराशिः सः राशिः तु गता। ततश्च हा हा मुषितोऽस्मि वञ्चितोऽस्मि चोरितः अस्मि वञ्चितः अस्मि इति जल्पन् पृथ्वीतले मूर्छया निपपात। पपात सः निपपात। तत्र तत्र एवं पृथ्वीतले मूर्छया निपपात। खरन्दः किं किं कृत्वा स्थापितवान् आसीत्। सः तद्धनं केनापि प्रकारेण नष्टं न भवेत् इति कृत्वा बहु अत्यन्त श्रद्धया जागरूकतया स्थापितमासीत्। तां सा धनराशिः इदानीं पूर्णरूपेण गता। तद्दुःखेन सह पृथ्वीतले मूर्छया निपपात। मूर्छया सह तत्र पतितवान्। ततः क्षणात् चेतना लब्ध्वा सः भूयोपि समुत्थाय फुत्कर्तुम् आरब्धवान्। अर्थात् पुनः उत्थाय तस्य निन्दां कर्तुम् आरब्धवान्। कस्य फुत्कर्तुं? फुत्कारः इति कस्यचित् निन्दां करोति इत्यादि अर्थे फुत्करोति इति शब्दः। अपर फुत्करोति इति यदा वयं चुल्लिकायाः भवति, यदा पुरातनकाले गृहे यदा अग्निं ज्वालयति तर्हि तत्रापि फुत्करोति इति वदति। फुत्करोति इति एक पैप् एक नालीं स्वीकृत्य चुल्लिकायाः अधः तत्र वयं अग्निज्वालनाय तत्र वयं वायुं एतत् कुर्मः। किं वदामः, किं तस्य वदति, धुमाति इति क्रियापदमस्ति तस्य कृते। धुमाति इति वदति। धुमाति शङ्खं दत्मौ प्रतापवान्। धुमा इति अस्ति। धुमा धातु टु ब्लो इत्यर्थे इति फुत्कारः भवति। परन्तु अत्र तु फुत्कारः इति फुत्करोति इत्युक्ते तस्य निन्दां करोति। भो आषाढभूते क्व मां वञ्चयित्वा गतोऽसि? अरे मम वञ्चनां कृत्वा भवान् कुत्र गतवान्? क्व मां वञ्चयित्वा गतः असि? देहि मे प्रतिवचनं। कुत्र अस्ति भवान्? कृपया शीघ्रम् उत्तरं वदतु इति सः वदति। प्रतिवचनं ददातु, देहि मे प्रतिवचनं, मह्यं प्रतिवचनं ददातु इति वदति। एवं बहु विलप्य तस्य पदपद्धतिम् अन्वेषयन् वयं च आषाढभूदिना इति प्रजल्पन् शनैः प्रस्थितः। कथायाः द्वितीय स्वयंकृतार्थस्य उदाहरणं तदेव द्वितीयं। वयं च आषाढभूदिना इति जम्बुको हुडुयुद्धेन वयं च आषाढभूदिना। आषाढभूदिना तदपि स्वयंकृतं तदेव। एवं बहु विलप्य तस्य पदपद्धतिम् अन्वेषयन्, पदपद्धतिम् इत्युक्ते पादमार्गं, यदा सः तस्य पादस्पर्शः यत्र जातः तत् पद्धतिः अस्ति खलु, पादपद्धतिम् अन्विष्यन् इति तत्र पादचिह्नम् इति उच्यते। पादचिह्नम् अन्विष्यन् वयं च आषाढभूतिना इति प्रजल्पन् शनैः प्रस्थितः। ततः तमन्विष्य आषाढभूतिम् अन्विष्य सः ततः प्रस्थितवान्। इदानीम् अग्रे गच्छति कथा। तत्र सः अथैवं गच्छत् सायन्तनसमये कश्चित् ग्रामम् आससाद। गत्वा अग्रे गत्वा सः तत्र सायङ्कालपर्यन्तं सायन्तनसमये कश्चित् ग्रामम् आससाद। नवीनं ग्रामं तत्र प्राप्तवान् सः। अथ तस्मात् ग्रामात् कश्चित् कौलिकः सभार्या मद्यपानकृते समीपवर्तिनि नगरे प्रस्थितः। तत्र एवमस्ति, यदा तस्मात् ग्रामात् कश्चित् कौलिको नाम तन्तुवायः यः वस्त्रनिर्माणं करोति सः कौलिकः इति उच्यते। कश्चन कौलिकः सभार्यः तस्य पत्न्या सह मद्यपानकृते सः अदिनं कार्यं कृतवान्। इदानीं सायङ्काले किञ्चित् मद्यपानं कर्तुं, तदपि ग्रामेण नगरस्य बार् गत्वा मद्यपानं कर्तुं मद्यपानकृते समीपवर्तिनि नगरे प्रस्थितः। समीपवर्ती नगरमस्ति, तम् उद्दिश्य सः यदा निर्गतः। देवशर्मापि तम् आलोक्य प्रोवाच।
अर्थात् पतिपत्न्यो दृष्टः तम आलोक्य प्रोवाच भो भद्र वयं सूर्योढा अतिथयः तव अन्तिकं प्राप्ताः न कमपि अत्र ग्रामे जानीमः तद्गृह्यताम् अतिथिधर्मः इति उक्तवान् सः। अर्थात् इदानीं वयम् अत्र ग्रामे नवीनतया आगताः। कदा? सूर्योढः इति प्रयोगः। सूर्योढः इत्युक्ते यः सूर्यास्तमनकाले यः गृहम् आयाति तस्य सूर्योढः इत्युच्यते। सूर्योढः नाम सूर्यास्तमनकाले यः गृहं प्राप्नोति सः सूर्योढः। तर्हि एषः वदति अहं सूर्योढः अस्मि, वयं सूर्योढः अतिथयः, अर्थात् अस्तमनकाले आगतः अतिथि। तव अन्तिकं प्राप्तः, भवत्समीपं प्राप्तः। न कमपि अत्र ग्रामे जानीमः, एतस्मिन् ग्रामे अहं कमपि न जानामि। तद्गृह्यताम् अतिथिधर्मः, अर्थात् भवान् इदानीम् अतिथिधर्मस्य अनुसरणं करोतु, अर्थात् मम सत्कारं करोतु इति देवशर्मा तं किं कौलिकम् उद्दिश्य वदति, तन्तुवायम् उद्दिश्य वदति। उक्तं च तदर्थं सः एवम् एकं सुभाषितमपि वदति। सम्प्राप्तोऽतिथिसायं सूर्योढो गृहमेधिनां पूजया तस्य देवत्वं प्रयान्ति गृहमेधिनः। सम्प्राप्तोऽतिथि सायं, अर्थात् यः अतिथिः तत्र सायंकाले सूर्यास्तसमये प्राप्तः अतिथिः तत्र कथं भवेत्? सूर्यास्तकाले गृहम् आगतवतः तस्य किं करणीयं? सूर्योढः अस्ति खलु, सूर्योढः तत्र अतिथिः भवति, तस्य तत्र अप्रणायो अतिथिसायं सूर्योढो गृहमेतिनाम् इति अस्ति। मम हस्ते यत् पुस्तकमस्ति तत्र तु सम्प्राप्तो अतिथिसायम् इति अस्ति। अस्तु, सम्प्राप्तो अतिथिसायम् इति पश्यामः वयं। तत्र यः अतिथिः सायंकाले सूर्यास्तमनसमये अप्रणाय्यः इति माननीयः इत्यर्थे भवति तत्र। अस्तु, तत्र सम्प्राप्तः अतिथिः सायं सूर्योढः गृहमेधिनां पूजया तस्य देवत्वं प्रयान्ति गृहमेधिना इति अस्ति। अर्थात् तस्य आशयः एवमस्ति, सूर्यास्तकाले गृहं यः आगच्छति तस्य माननीयस्य किम् अतिथेः आदित्यकरणेन किं भवति? पूजयति आदित्यकरणेन किं भवति? गृहमेथी इत्युक्ते गृहस्थः किं भवति? किं प्राप्नोति? देवत्वं प्रयान्ति, देवत्वं प्राप्नुवन्ति, देवानुग्रहं प्राप्नुवन्ति इत्यर्थः अतिथिपूजया। तत्र यः सायंकाले गृहे यः अतिथिः आयाति गृहं तस्य सेवया देवत्वं प्राप्नुवन्ति गृहमेधिनः। गृहमेधिनः इत्युक्ते गृहस्थाः। गृहस्थाश्रमं गृहस्थं गृहमेधिनां समीपं ये सायंकाले अतिथयः आगच्छन्ति माननीयाः तस्य पूजा करणीया इति अस्ति। तथा च तृणानि ततोपि इतोपि अग्रेपि वदति सः। तृणानि भूमिरुदकं वाक्चतुर्थी च सुनृता सतामेतानि हर्मेषु नोच्छिद्यन्ते कदाचन। यदि यः कोऽपि एवं करोति, सूर्योढः अतिथिः तस्य पूजां यदि करोति तर्हि किं भवति? तस्य गृहे तस्मै किं देयमस्ति? तृणानि भूमिः। तत्र एवं यदि पूजां करोति चेत् एतानि वस्तूनि किं? तृणानि, तृणनिर्मितः कटः अथवा तादृश उपवेशनसाधनं, भूमिः, पुनः किमस्ति? उदकं, जलं, पानाय जलं, तदनन्तरं किमस्ति? वाक् मधुरा वाणी इत्येतानि चतुर्थी इति। वाक् चतुर्थी च सूनृता। एतत् सर्वं किमपि कदापि वियुक्तानि न भवन्ति इत्यर्थः। इत्युक्ते एतत् सर्वं सर्वदा गृहे भवन्ति। किं? तृणानि भूमिरुतक वाक् चतुर्थी च सूनृता सतामेतानि हर्मेषु
न उच्छिद्यन्ते इति। अर्थात् एतत् सर्वं सूनृता इति तत्र एतेषामपि सम्पत्तिः एतत् सर्वं सताम् एतानि कर्मेषु न उच्छिद्यन्ते कदाचन। कदापि एतत् सर्वं सत्पुरुषाणां गृहे कदापि किं न भवति, कदापि वियुक्तानि न भवन्ति। इत्युक्ते सर्वदा एतत् सर्वं भवति तेषां गृहे, अर्थात् एतत् सर्ववस्तु सम्पत्तिः भवति इति सारांशः। स्वागतेनाग्नयस्तृप्ता आसनेन शतक्रतुः पादशौचेन पितरो ह्यर्घाच्छम्भुस्तथादितेः। के प्रसन्नाः भवन्ति केन कारणेन इति वदन्ति। स्वागतेन अग्नयः तृप्ताः भवन्ति, अतिथेः स्वागतकरणेन अग्नयः तृप्ताः भवन्ति। पुनः अतिथेः आसनेन आसनकल्पनेन किं भवति, शतक्रतुः इन्द्रः तृप्तः भवति। पुनः किमस्ति, तस्य पादशौचेन तस्य पादप्रक्षालनेन अतिथेः पादप्रक्षालनेन पितरः तृप्ताः भवन्ति। तदनन्तरम् अर्घदानेन तेषां भोजनादिदानेन अतिथये अर्घदानेन भगवान् शङ्करः तृप्यति, भगवान् शङ्करः अपि तत्र तृप्यति इति। अर्थात् एतत् सर्वम् अतिथिपूजायाः फलम्। स्वागतेन अग्नि, आसनेन इन्द्रः, पादशौचेन पितरः, अनन्तरं भोजनादिदानेन शम्भुः यदा प्रसन्नाः भवन्ति इति तद्वा उक्तम्। तदनन्तरं पुनः कौलिकोऽपि तच्छ्रुत्वा भार्यामाह। इदानीं कथा इदानीम् अग्रे गच्छति। कौलिकः तन्तुवायः एतत् श्रुत्वा भार्यां प्रति मद्यपानार्थं निर्गतौ। एतत् श्रुत्वा भार्यामाह, प्रिये गच्छ, त्वम् अतिथिम् आदाय गृहं प्रति पादशौच भोजन शयनादिभिः सत्कृत्य त्वं तत्रैव तिष्ठ, अहं तव कृते प्रभूतं मद्यम् आनेष्यामि इति उक्तवान्। इदानीं भवती किं करोतु, गच्छ, त्वम् अतिथिमादाय गृहं प्रति, अतिथिमपि स्वीकृत्य गृहं गत्वा किं करोतु, पादशौचादिकं पादप्रक्षालनं कारयतु, भोजनं ददातु तस्मै, शयनस्य व्यवस्थां कल्पयतु। एतत् सर्वं कृत्वा भवती यदा तिष्ठति त्वं तत्रैव तिष्ठ, एतत् सर्वं सत्कृत्य एतत् उत्तमकार्यं कृत्वा तत्रैव तिष्ठ, अहं तव कृते प्रभूतं मद्यम् आनयिष्यामि, भवत्याः पातुं मद्यम् अहम् आनयिष्यामि मद्यशालातः इति सः वदति। एवम् उक्त्वा सः प्रस्थितः। एतस्य पत्नी किञ्चित् चपला अस्ति, तस्याः कश्चित् जारः अस्ति, कस्य, कौलिकस्य पत्न्याः कश्चित् जारः अस्ति, सोऽपि किञ्चित् पुंश्चली अस्ति, अर्थात् तस्य पत्युः उपरि तस्य एवं नास्ति, इच्छा नास्ति। तर्हि सापि भार्या पुंश्चली इत्युच्यते। पुंश्चली इति परपुरुषं प्रति गच्छति या, सा पुंश्चली इत्युच्यते। सापि भार्या पुंश्चली तम् आदाय किं कृतवान्, प्रहसितवदना देवदत्तं मनसि ध्यायन्ती गृहं प्रति प्रतस्ते। इदानीं कश्चन नवीनं पात्रम् आगतं, देवदत्तः। देवदत्तः इति एतस्य तन्तुवायपत्न्याः जारः, तन्तुवायपत्न्याः जारः, कामुकः अस्ति। तर्हि सापि भार्या पुंश्चली तम् आदाय प्रहसितवदना देवदत्तं मनसि ध्यायन्ती, देवदत्तः इति तस्य नाम, तस्याः जारस्य नाम, तं मनसि ध्यायन्ती गृहं प्रति प्रतस्थे। एतं स्वीकृत्य, कं स्वीकृत्य, एतं देवशर्माणं स्वीकृत्य। अथवा साध्वितमुच्यते, यदा पुंश्चलीनां कदा परमसुखं भवति जारसंसर्गाय, तस्मिन् विषये वदति, पश्यतु। दुर्दिवसे खनतिमिरे दुस्सञ्चारासु नगरवीथिषु पत्युर्विदेशगमने परमसुखं जघनचपलायाः इति। जघनचपलायाः इति, जघनचपला नाम दुर्वृत्ता नारी इत्यर्थः। जघनचपला नाम दुर्वृत्ता इत्यर्थः। यदा यदा दुर्वृत्तानां नारीणां, कुलटायाः नार्याः कदा अत्यन्तं सुखं भवति, दुर्दिवसे, दुर्दिवसे इति, मेघाच्छन्ने दिवसे,
पुनः घनतिमिरे अत्यगाढान्धकारे दुस्सञ्चारासु नगरवीथिषु अर्थात नगरमार्गेषु सञ्चारः यत्र अतीव क्लेशः भवति तादृशे स्थाने पत्युर्विदेशगमने यदा पति गृहे नास्ति कुत्रचित् गतवान् तदा जघनचपलायाः परमसुखं कुलटानां नारीणां परमसुखम् इति अस्ति। तथा च पर्यङ्गं स्वास्तरणं पतिमनुकूलं मनोहरं शयनं तृणमिव लघुमन्यन्ते कामिन्या चौर्यरतलुब्धाः। यस्य जघनचपलायाः तत्र चौर्यरतं रुचिः अस्ति, यत्र जारसंसर्गे रुचिः अस्ति तासां नारीणां कृते पर्यङ्गम् अर्थात् तत्र कामिन्यः उत्तमेन स्व आस्तरणं पर्यङ्गम् उत्तम आस्तरणेन युक्तं मञ्चम् अनुकूलं पतिं प्रियं पतिं मनोहरं शयनं रमणीयां शय्यां तृणमिव लघुमन्यन्ते तृणमिव कल्पयित्वा चारसंसर्गार्थं गच्छति इत्यर्थः। स्वगृहं वा स्वपतिः वा स्वपर्यङ्गं वा तत्सर्वं तृणमिव गत्वा ताः किं कुर्वन्ति ताः तदर्थम् अग्रे गच्छन्ति इत्यर्थः। तत्र इतोपि तत्र वदति तत्र एष एव विषयः एवम् अग्रे करोति। अहम् एतद् श्लोकद्वयम् अहं किञ्चित् स्किप् करोमि। विषयः स एव तत्र एवमस्ति एतादृशीनां महिलानां कीदृशस्वभावः इत्यादि दृष्ट्वा तद् इदानीं भवन्तः अग्रे कौलिकभार्या गृह इतः वदामि। अथ कौलिकभार्या गृहं गत्वा देवशर्मणे गदा आस्तरणं भग्नां च खट्वां समर्प्य इदमाह। किम् उक्तवान्? इदानीं कौलिकभार्या तन्तुवाय पत्नी गृहं गतवती। देवशर्मणे किं दत्तवती? सा देवशर्मणे शयनाय एकं मञ्चं दत्तवती, परन्तु सः मञ्चः किञ्चित् भग्नः आसीत्, सम्यक् न कृतवती सा, कारणं तस्याः त्वरा आसीत् जारसंसर्गाय। तर्हि देवशर्मणे किं कृतवती सा? तत्र आस्तरणमपि गत आस्तरणम् इत्युक्ते भग्नं यत्किमपि तत्र पुरातनं तादृशम् आस्तरणां भग्नं च खट्वां समर्प्य इदमाह। भो भगवन्, याहं स्वसखीं ग्रामादभ्यागतां सम्भाव्य द्रुतम् आगच्छामि। अर्थात् इदानीं मम सखी ग्रामात् आगता अस्ति, तर्हि तां दृष्ट्वा एकवारं मिलित्वा इदानीं शीघ्रं प्रत्यागमिष्यामि इति सम्भाव्य द्रुतम् आगच्छामि। तावत् त्वया अस्मद्गृहे अप्रमत्तेन भाव्यम् इति उक्तवती। अर्थात् इमं शीघ्रं गत्वा आगमिष्यामि, तावत् पर्यन्तं भवान् अत्र निश्चिन्तः भूत्वा तत्र भवता अस्माकं गृहे जागरूकतया भवान् तिष्ठतु, अप्रमत्तेन भाव्यम् इति उक्तम्। किञ्चित् इत्युक्ते इदानीं गृहरक्षणमपि तस्य उपरि स्थापयित्वा एषा ततः निर्गता। एवमभिधाय शृङ्गारविधिं विधाय यावत् देवदत्तमुद्दिश्य व्रजति। अर्थात् इदानीं शृङ्गारविधिं कृतवती, सम्यक् वेशभूषादिकं कृत्वा यावत् देवदत्तमुद्दिश्य व्रजति गच्छति। तावत् तस्मिन्नेव क्षणे तावत् तद्भर्ता सम्मुखः मतविह्वलाङ्गः मुक्तकेशः पदे पदे प्रस्खलन् गृहीतमद्यभाण्डः समभ्येति। अर्थात् तत्र सः आगतवान्। कः? तस्याः पतिः तस्मिन्नेव क्षणे तत्र आगतः। कथं? मतविह्वलाङ्गः सम्यक् पीतवान् अस्ति। मतविह्वलाङ्गः पूर्ण मद्यपानेन विह्वलशरीरः सः। मुक्तकेशः केशाः पदे पदे प्रस्खलन्, अर्थात् चलितुमपि न शक्नोति सः, चलितुमपि न शक्नोति। तत्र तदा कथमस्ति? तस्य अङ्गानि विह्वलानि, केशाः उन्मुक्ताः, पदे पदे स्खलति, पतितुं गच्छति, स्खलति। गृहीतमद्यभाण्डः, पत्न्याः कृते यथेष्टं मद्यमपि अस्ति हस्ते, तत् स्वीकृत्य समभ्येति, प्राप्नोति। तं च दृष्ट्वा सा द्रुततरं व्याकुट्य स्वगृहं प्रविश्य मुक्तशृङ्गारवेषा यथा पूर्वम् अभवत्। तं च दृष्ट्वा,
अर्थात पतिं दृष्ट्वा सा द्रुततरं व्याकुट्य, व्याकुट्य इत्युक्ते परावृत्य इत्यर्थः, परावृत्य इति, सा यदा यूटर्न् कृतवती सा शीघ्रं व्याकुट्य, व्याकुट्य इत्युक्ते यूटर्न्, व्याकुट्य इति स्वगृहं प्रविश्य मुक्तशृङ्गारवेषा, इदानीं सर्व शृङ्गारादिकं सर्वं निष्कास्य अलङ्कारादिकं निस्सार्य यथा पूर्वम् अभवत्, यथा पूर्वं यदा आगता तदैव उपविष्टा सा। इदानीं कौलिकस्य तदनन्तरं तस्य पत्न्योः मध्ये किं वृत्तं प्रचलिष्यति, तयोर्मध्ये इदानीं महती कथा भवति अग्रे, तां कथां वयम् अग्रिमरविवासरे पश्यामः। हरिः ओम्। उत्तमा अद्यतनी कथा आसीत्। एकस्यायाः कथायाः अर्थः तथा च नवीनायाः कथायाः आरम्भः। कुतः अग्रे किं भवति इति ज्ञातुं वयं सर्वे उत्सुकाः स्मः। तदर्थं पुनः अग्रिमरविवासरे वयम् एतस्मिन्नेव समये पुनर्मिलामः। इदानीम् अहं प्रार्थनां गायामि। विश्वकल्याणार्थं भवन्तः सर्वेपि मया सह प्रार्थनां गायन्तु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शान्तिः। हरिः ओम। पुनः अहं धन्यवादं व्याहरामि। वयम् अग्रिमरविवासरे पुनर्मिलामः। धन्यवादः।